श्रीवाराही कवचम्। अस्य श्रीवाराही कवचस्य त्रिलोचन ऋषिः अनुष्टुप् छन्दः। श्रीवाराही देवता ॐ बीजम् ग्लौं शक्तिः स्वाहेति कीलकम्। मम सर्वशत्रुनाशनार्थे जपे विनियोगः। ध्यानम् ध्यात्वेन्द्रनीलवर्णाभाम् चन्द्रसूर्याग्निलोचनाम् विधिविष्णुहरेन्द्रादि मातृभैरवसेविताम् ज्वलन्मणिगणप्रोक्त मकुटामाविलम्बिताम् अस्त्रशस्त्राणि सर्वाणि तत्तत्कार्योचितानि च एतैः समस्तैर्विविधम् बिभ्रतीम् मुसलम् हलम् पात्वा हिंस्रान् हि कवचम् भुक्तिमुक्तिफलप्रदम् पठेत् त्रिसन्ध्यम् रक्षार्थम् घोरशत्रुनिवृत्तिदम् वार्ताली मे शिरः पातु घोराही फालमुत्तमम् नेत्रे वराहवदना पातु कर्णौ तथाञ्जनी घ्राणम् मे रुन्धिनी पातु मुखम् मे पातु जन्धिनी पातु मे मोहिनी जिह्वाम् स्तम्भिनी कण्ठमादरात् स्कन्धौ मे पञ्चमी पातु भुजौ महिषवाहना सिंहारूढा करौ पातु कुचौ कृष्णमृगाञ्जिता नाभिं च शङ्खिनी पातु पृष्ठदेशे तु चक्रिणी खड्गं पातु च कट्यां मे मेढ्रं पातु च खेदिनी गुदं मे क्रोधिनी पातु जघनं स्तम्भिनी तथा चण्डोच्चण्डश्चोरुयुगम् जानुनी शत्रुमर्दिनी जङ्घाद्वयम् भद्रकाली महाकाली च गुल्फयोः पादाद्यङ्गुलिपर्यन्तम् पातु चोन्मत्तभैरवी सर्वाङ्गम् मे सदा पातु कालसङ्कर्षणी तथा युक्ता स्थितम् नित्यम् सर्वपापात् प्रमुच्यते सर्वे समर्थ्य संयुक्तम् भक्तरक्षण तत्परम् समस्तदेवता सर्वम् सव्यम् विष्णोः पुरार्धने सर्वशत्रुविनाशाय शूलिना निर्मितम् पुरा सर्वभक्तजनाश्रित्य सर्वविद्वेषसंहतिः वाराही कवचम् नित्यम् त्रिसन्ध्यम् यः पठेन्नरः तथाविधम् भूतगणा न स्पृशन्ति कदाचन आपदः शत्रुचोरादि ग्रहदोषाश्च सम्भवाः माता पुत्रम् यथा वत्सम् धेनुः पक्ष्मेव लोचनम् तथाङ्गमेव वाराही रक्षा रक्षति सर्वदा। इति श्रीवाराह कवचम् सम्पूर्णम्।